नमस्ते प्रिय प्रेक्षकः। अत्र श्रीमदा वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः ज्ञानविज्ञानयोगमिति 7th अध्यायात् समुद्रतः 7th श्लोकः अहमत्र पठामि। मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। अथ श्लोकस्य पदच्छेदः। मत्तः परतरं न अन्यत् किञ्चित् अस्ति धनञ्जय मयि सर्वम् इदं प्रोतं सूत्रे मणिगणाः इव। अनन्तरम् अन्वयः। हे धनञ्जय, मत्तः परतरम् अन्यत् किञ्चित् न अस्ति सूत्रे मणिगणाः इव मयि सर्वम् इदं प्रोतम्। अन्ते सारांशश्च। भगवान् कृष्णः इत्थम् अर्जुनं प्रति उपदिशति। भो धनञ्जय अर्जुन, सर्वस्य प्रपञ्चस्य कारणभूतः सन् सर्वात्मास्वरूपेण वर्तमानः मत्तः परं यत्किञ्चित् न अस्ति। यथा मणिगणाः सूत्रे प्रोताः भवन्ति तद्वत् सर्वप्रपञ्चः मयि प्रोतं भवतीति श्लोकस्य सारांशः। धन्यवादः।